अस्मद्गुरुपरम्परायै नमो नमः। श्री पाञ्चरात्रे अग्निमुखम् अनुवर्तनभागः। ॐ कं ब्रह्मणे नमः। ॐ अं विष्णु। ॐ कं ब्रह्मणे स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ ईं ईशानाय स्वाहा इति पीठस्य दक्षिणपार्श्वे ध्यायन् जुहुयात्। ॐ कं ब्रह्मणे स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ ईं ईशानाय स्वाहा इति पीठस्य दक्षिणपार्श्वे कुण्डस्य दक्षिणपार्श्वे ध्यायन् जुहुयात्। ॐ कं ब्रह्मणे स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ ईं ईशानाय स्वाहा इति कुण्डस्य दक्षिणपार्श्वे ध्यायन् जुहुयात्। ॐ कं ब्रह्मणे स्वाहा। ॐ अं विष्णवे स्वाहा। ॐ ईं ईशानाय स्वाहा इति कुण्डस्य दक्षिणे पार्श्वे ध्यायन् जुहुयात्। ॐ सनत्कुमाराय स्वाहा। ॐ सनकाय स्वाहा। ॐ सनन्दनाय स्वाहा इति पीठस्य उत्तरपार्श्वे ध्यायन् जुहुयात्। ॐ सनत्कुमाराय स्वाहा। ॐ सनकाय स्वाहा। ॐ सनन्दनाय स्वाहा इति पीठस्योत्तरे पार्श्वे ध्यायन् जुहुयात्। ॐ सनत्कुमाराय स्वाहा। ॐ सनकाय स्वाहा। ॐ सनन्दनाय स्वाहा इति पीठस्योत्तरपार्श्वे तरे पार्श्वे ध्यायन् जुहुयात्। ॐ सनत्कुमाराय स्वाहा। ॐ सनकाय स्वाहा। ॐ सनन्दनाय स्वाहा इति पीठस्योत्तरे पार्श्वे ध्यायन् जुहुयात्। ॐ दुर्गायै स्वाहा। ॐ विघ्नेशाय स्वाहा। ॐ नारदाय स्वाहा इति पीठस्य पश्चिमपार्श्वे ध्यायन् जुहुयात्। ॐ दुर्गायै स्वाहा। ॐ विघ्नेशाय स्वाहा। ॐ नारदाय स्वाहा इति कुण्डस्य पश्चिमे पार्श्वे ध्यायन् जुहुयात्। ॐ दुर्गायै स्वाहा। ॐ विघ्नेशाय स्वाहा। ॐ नारदाय स्वाहा ॐ इति कुण्डस्य पश्चिमे पार्श्वे ध्यायन् जुहुयात्। ॐ दुर्गायै स्वाहा। ॐ विघ्नेशाय स्वाहा। ॐ नारदाय स्वाहा इति कुण्डस्य पश्चिमे पार्श्वे ध्यायन् जुहुयात्। ध्यायन् जुहुयात्। ॐ अस्मद्गुरुभ्यः स्वाहा। ॐ अस्मत्परमगुरुभ्यः स्वाहा। ॐ अस्मत्परमेष्ठिगुरुभ्यः स्वाहा। ॐ अस्मत्सर्वगुरुभ्यः स्वाहा इति पीठस्य वायव्यकोणे ध्यायन् जुहुयात्। ॐ अस्मद्गुरुभ्यः स्वाहा। ॐ अस्मत्परमगुरुभ्यः स्वाहा। ॐ अस्मत्परमेष्टिगुरुभ्यः स्वाहा। ॐ अस्मत्सर्वगुरुभ्यः स्वाहा इति पीठस्य वायव्यकोणे ध्यायन् जुहुयात्। ॐ अस्मद्गुरुभ्यः स्वाहा। ॐ अस्मत्परमगुरुभ्यः स्वाहा। ॐ अस्मत्परमेष्टिगुरुभ्यः स्वाहा। परमेष्ठिगुरुभ्यः स्वाहा। ॐ अस्मत्सर्वगुरुभ्यः स्वाहा इति पीठस्य इति कुण्डस्य वायव्यकोणे ध्यायन् जुहुयात्। ॐ अस्मद्गुरुभ्यः स्वाहा। ॐ अस्मत्परमगुरुभ्यः स्वाहा। ॐ अस्मत्परमेष्ठिगुरुभ्यः स्वाहा। ॐ अस्मत्सर्वगुरुभ्यः स्वाहा इति कुण्डस्य वायव्यकोणे ध्यायन् जुहुयात्। ॐ अस्मद्गुरुभ्यः स्वाहा। ॐ अस्मत्परमगुरुभ्यः स्वाहा। ॐ अस्मत्परमेष्टि गुरुभ्यः स्वाहा। ॐ अस्मत्सर्वगुरुभ्यः स्वाहा इति कुण्डस्य वायव्यकोणे ध्यायन् जुहुयात्। इति योगपीठं परिकल्प्य गन्धपुष्पधूपदीप चतुरुपचारान् घृतेन जुहुयात्। ॐ इति योगपीठं परिकल्प्य गन्धपुष्पधूपदीप चतुरुपचारान् घृतेन जुहुयात्। ॐ इति योगपीठं परिकल्प्य गन्धपुष्पधूपदीपचतुरुपचारान् घृतेन जुहुयात्। इति योगपीठं परिकल्प्य गन्धपुष्पधूपदीप चतुरुपचारान् घृतेन जुहुयात्। ॐ गन्धमिदं गृहाण स्वाहा। ॐ गन्धमिदं गृहाण स्वाहा। ॐ गन्धमिदं गृहाण स्वाहा। ॐ गन्धमिदं गृहाण स्वाहा। गन्धमिदं गृहाण स्वाहा। ॐ पुष्पमिदं गृहाण स्वाहा। ॐ धूपमिदं गृहाण स्वाहा। ॐ दीपमिदं गृहाण स्वाहा। ॐ गन्धमिदं गृहाण स्वाहा। ॐ पुष्पमिदं गृहाण स्वाहा। ॐ धूपमिदं गृहाण स्वाहा। ॐ दीपमिदं गृहाण स्वाहा। ॐ गन्धमिदं गृहाण स्वाहा। ॐ पुष्पमिदं गृहाण स्वाहा। ॐ धूपमिदं गृहाण स्वाहा। ॐ दीपमिदं गृहाण स्वाहा। ॐ गन्धमिदं गृहाण स्वाहा। ॐ पुष्पमिदं गृहाण स्वाहा। ॐ धूपमिदं गृहाण स्वाहा। ॐ दीपमिदं गृहाण स्वाहा। ततः अग्निमध्यस्थयोगासने मूलबिम्बं यथा वर्तते। ततः अग्निमध्यस्थं योगासने मूलबिम्बं यथा वर्तते। ततः अग्निमध्यस्थं योगासने मूलबिम्बं यथा वर्तते। ततः अग्निमध्यस्थं योगासने मूलबिम्बं यथा वर्तते। तथा साकारं ध्यात्वा मन्त्रन्यासं कुर्यात्। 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 अष्टाक्षरी मन्त्रन्यासः। कुण्डस्थ भगवती स्थितिन्यासः। ॐ राम इति। ततः अग्निमध्यस्थं योगासने मूलबिम्बं यथा वर्तते तथा साकारं ध्यात्वा मन्त्रन्यासं कुर्यात्। ततः अग्निमध्यस्थं योगासने मध्यस्थयोगासने मूलबिम्ब यथा वर्तते तथा साकारं ध्यात्वा मन्त्रन्यासं कुर्यात्। ओम कं ब्रह्मणे स्वाहा। ओम कं ब्रह्मणे स्वाहा। ओम अं विष्णवे स्वाहा। ओम ईं ईशानाय स्वाहा इति कुण्डस्य दक्षिणपार्श्वे ध्यायन् जुहुयात्। ओम सनत्कुमाराय स्वाहा। ओम सनकाय स्वाहा। ओम सनन्दनाय स्वाहा इति कुण्डस्योत्तरे पार्श्वे ध्यायन् जुहुयात्। ओम दुर्गायै स्वाहा। ओम विघ्नेशाय स्वाहा। ओम नारदाय स्वाहा इति कुण्डस्य पश्चिमे पार्श्वे ध्यायन् जुहुयात्। ओम अस्मद्गुरुभ्यः स्वाहा। ओम अस्मत्परमगुरुभ्यः स्वाहा। ओम अस्मत्परमेष्ठिगुरुभ्यः स्वाहा। ओम अस्मत्सर्वगुरुभ्यः स्वाहा इति पीठस्य वायुव्यकोणे ध्यायन् जुहुयात् इति योगपीठं परिकल्प्य गन्ध पुष्प धूप दीप चतुरोपचारान् घृतेन जुहुयात्। ॐ गन्धमिदं गृहाण स्वाहा। ॐ पुष्पमिदं गृहाण स्वाहा। ॐ धूपमिदं गृहाण स्वाहा। ॐ दीपमिदं गृहाण स्वाहा। ततः अग्निमध्यस्थ योगासने मूलबिम्बं यथा वर्तते तथा साकारं ध्यात्वा मन्त्रन्यासं कुर्यात्। हरिः ओम्। हरिः ओम्।